और स्वच्छ ऊर्जा से अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। भारतयात्रायै आगतम् अंगोलादेशस्य राष्ट्रपतिः जो लोरेन्को इत्यसौ अद्य प्रधानमन्त्रिणं नरेन्द्रमोदिनं सम्मिलेत्। एतदवसरे अनेकेषु सन्धिपत्रेषु स्यात् हस्ताक्षरम्। पाकिस्तानदेशेन विलम्बरात्रौ नियन्त्रणरेखायां पुनः गोलिकावर्षणं कृतम्। यदीयमुत्तरं भारतीयसेनया तथैव प्रदत्तम्। भारतेन पाकिस्तानदेशस्य सूचनाप्रसारणमन्त्रिणः अताउल्लाह तरार इत्येतस्य एक्स इत्येतत् सामाजिकपटललेखा भारते निषिद्धा। वेव्स इत्येतस्य शिखरसम्मेलनस्य अद्य तृतीयं दिनं। सूचनाप्रसारणमन्त्रालयः जनसञ्चारमनोरञ्जनक्षेत्रयोः आङ्किकीयविवरणपरं पुस्तकं प्रवर्तयेत्। भारतस्य उत्तरवर्तिनि पश्चिमवर्तिनि च क्षेत्रेषु अद्य धूलिझञ्झावातस्य अथ च अल्पवृष्टेः सम्भावना। ऋतुविभागः दक्षिणवर्तिषु राज्येषु अतिवृष्टेः सञ्चेतनापरां सूचनां प्रावर्तयत्। ऑस्ट्रेलियादेशे निर्वाचनक्रमे मतदानं प्रवर्तमानम्। एन्थनी एल्बनीज़ इत्येतस्य लिबर् पार्टी इत्येतत् दलं, पीटर डटन इत्येतस्य च लिबरल पार्टी इत्येतत् दलम् अन्तरा प्रमुखतया निर्वाचनपरं भवेत् रणम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याम् अंगोलादेशस्य राष्ट्रपतिना जुआओ मैनुअल गोन्साल्वेस लोरेन्को इत्यनेन सह प्रतिनिधिमण्डलस्तरीयां वार्तां कुर्यात्। वार्तानां पश्चात् उभयोः देशयोः मध्ये विविधक्षेत्रेषु द्विपक्षीयसहयोगसंवर्धनाय अनेकेषु सन्धिपत्रेषु हस्ताक्षराणि भवेयुः इति आशास्यते। अंगोलादेशस्य राष्ट्रपतिः भारतस्य त्रिदिवसीयराजकीययात्रायै ह्यः नवदिल्लीं प्राप्तः। विमानपत्तने तस्य विशेषं स्वागतं सम्पन्नम्। तेन सह एकमुच्चस्तरीयं प्रतिनिधिमण्डलमपि आगतमस्ति। अथापि अद्य तस्य राष्ट्रपतिभवनप्राङ्गणे औपचारिकं स्वागतं स्यात्। असौ राष्ट्रपतिपदासीनया द्रौपदी मुर्मू वर्यया सह अपि विभिन्नप्रकरणेषु चर्चां कुर्यात्। अवधेयमस्ति यत् अंगोलादेशस्य राष्ट्रपतेः भारतयात्रा 38 वर्षाणां पश्चात् सम्पद्यते। पाकिस्तानदेशेन सततं संघर्षविरामस्य उल्लङ्घनं विधीयते। पाकिस्तानेन विलम्बरात्रौ नियन्त्रणरेखायां पुनः गोलिकावर्षणं कृतम्। पाकिस्तानदेशीयसेनया सततं नवमवारं नियन्त्रणरेखया युक्तेषु क्षेत्रेषु गोलिकावर्षणं कृतम्। यदीयमुत्तरं भारतीयसेनया तथैव प्रदत्तम्। प्रधानमन्त्री नरेन्द्र मोदी आन्ध्रप्रदेशाय सहस्रशः रूप्यकाणां विकासपरियोजनाः उपायनीकृतवान्। ह्यः अमरावतीनगरे विविधपरियोजनानां शुभारम्भं शिलान्यासं च असौ कृतवान्। एतासु परियोजनासु आन्ध्रप्रदेशे 7 राष्ट्रियराजमार्गपरियोजनानाम् उद्घाटनं सम्मिलितमस्ति। प्रधानमन्त्री 6 राष्ट्रियराजमार्गपरियोजनानाम् एकस्य च रेलमार्गपरियोजनायाः आधारशिलां स्थापितवान्। सहैव प्रधानमन्त्री आधारभूतसंरचनासम्बद्धानां नैकासां परियोजनानां शिलान्यासं कृतवान्। एतासु विधानसभा, उच्चन्यायालयः, सचिवालयः, प्राशासनिकभवनं, 250 आवासीयभवनानि सम्मिलितानि सन्ति। एतेषां निर्माणे सपादैकादशसहस्रकोटिरूप्यकाधिकराशेः व्ययः भवेत्। प्रधानमन्त्री आन्ध्रप्रदेशस्य एव नागायलङ्का इत्यत्र प्रायः 1,50,कोटिरूप्यकैः साध्यमानस्य प्रक्षेपणास्त्रपरीक्षणार्थं लक्ष्यवेधकस्थानस्य आधारशिलामपि स्थापितवान्। इंद्रलोक की राजधानी का नाम अमरावती था और अब अमरावती आंध्र प्रदेश की राजधानी है। ये सिर्फ संयोग नहीं है, ये स्वर्ण आंध्रा के निर्माण का भी शुभ संकेत है। स्वर्ण आंध्रा विकसित भारत की राह को मजबूत करेगा और अमरावती स्वर्ण आंध्रा के विजन को ऊर्जा देगी।
वैश्विक जनसंचार संवाद शिखर सम्मेलनस्य वेव्स इत्येतस्य अद्य तृतीयं दिनमस्ति। सूचना प्रसारण मन्त्रालयः जनसंचार मनोरञ्जन क्षेत्रयोः विगतवर्षस्य आङ्किकीय विवरणसम्बद्धां लिखितपुस्तिकामेकाम् अत्र प्रवर्तयेत्। एतद्धि जनसंचार मनोरञ्जन क्षेत्रयोः समयबद्धस्य विश्वसनीयस्य प्रामाणिकस्य व्यापकस्य च आङ्किकस्य आवश्यकतामादाय प्रशासनस्य जीवन्ततां दर्शयति। यतो हि जनसंचार मनोरञ्जन क्षेत्रं सेवाक्षेत्रस्य विशिष्टः भागः अस्ति, यत्र देशस्य अर्थव्यवस्थायाः विकासे योगदानस्य अपार क्षमता अस्ति। लब्धानुमित्यानुसारं वर्तमाने जनसंचार मनोरञ्जन क्षेत्रं प्रवर्धमानं क्षेत्रमस्ति इति। आन्ध्रप्रदेशस्य उपमुख्यमन्त्री पवनकल्याणः पहलगामस्य आतङ्क्याक्रमणं निन्दितवान्। सः उक्तवान् यत् पहलगामातङ्क्याक्रमणं समस्तदेशाय बृहत्तमकृष्णदिनेषु अन्यतममस्ति। सहैव तेन एवंविधे दुःखपूर्णकाले प्रधानमन्त्री मोदिनः नेतृत्वस्य प्रशंसा कृता। The Pahalgam terrorist attack has been one of the darkest days for the entire country. Even the blood was spilled in Kashmir. The blood spilled in Kashmir, it created tremors in the entire nation. And we had seen it personally, witnessed personally, the pain of the victims. For the Honorable PM Modi ji, he is leading the country through these tough times, and he assured all the citizens with stern action against the perpetrators of terrorism. I know this is very sensitive time, and Modi ji is carrying the nation's burden. नेशनल हेराल्ड इत्येतस्मिन् प्रकरणाभियोगे राहुल गांधी सोनिया गांधी इत्यनयोः समस्याः वर्धन्ते। एतस्मिन् प्रकरणे राउज एवेन्यू स्थितेन न्यायालयेन प्रवर्तननिदेशालयस्य आरोपपत्रे सोनिया गांधी राहुल गांधी स्वयं पित्रोदा इत्येतेभ्यः अन्येभ्यः च कांग्रेस दलस्य नेतृभ्यः सूचना प्रदत्ता। अनयोः अधिवक्तारौ न्यायालये मे मासस्य 8 दिनाङ्के तयोः पक्षं स्थापयेताम्। एतस्य वादप्रकरणस्य श्रवणानन्तरं राउज एवेन्यू इति न्यायालयः आरोपपत्रं संज्ञाय निर्णयं गृह्णीयात्। सम्मानेन सह वृद्धावस्था इत्येतस्मिन् विषये वरिष्ठ नागरिक कल्याण योजना कार्यक्रमे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या उक्तवती यत् देशाय समाजाय नवीन सन्ततये च एतत् अत्यन्तं महत्त्वपूर्णं यद् वयं स्ववृद्धनागरिकाणां सम्माननं कुर्याम। भारतप्रशासनेन वृद्धनागरिकाणां सम्माननं तेषां च जीवनं भद्रतरं विधातुम् अनेके उपायाः कृताः सन्ति, येषु आयुष्मान् भारत योजना प्रशस्यतरा अस्ति। कार्यक्रमस्य आयोजनं सामाजिक न्यायाधिकारिता मन्त्रालयेन राष्ट्रपतिभवनस्य सांस्कृतिककेन्द्रे कृतम्। एतदवसरे राष्ट्रपतिना सीनियर सिटिजन वेलफेयर पोर्टल इत्येतस्य वरिष्ठ नागरिक कल्याणपटलस्य लोकार्पणं कृतम्। ये प्रसन्नता की बात है कि भारत सरकार ने वरिष्ठ नागरिकों की सुरक्षा, स्वास्थ्य और जीवन की गुणवत्ता में सुधार के लिए अनेक कदम उठाए। आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना के अंतर्गत 70 वर्ष या उससे अधिक आयु के वरिष्ठ नागरिकों को 5 लाख रुपया प्रति परिवार तक का स्वास्थ्य कवरेज दिया जा रहा है। सामाजिक न्याय एवं अधिकारिता मंत्रालय द्वारा चलाए जा रही अटल वयो अभ्युदय योजना अभ्युदय वरिष्ठ नागरिकों को सशक्त बनाने के उद्देश्य से की गई एक व्यापक पहल। जम्मू कश्मीरस्य पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य निन्दनं समग्रे विश्वस्मिन् जायमानमस्ति। एतस्मिन् काले भारतयात्रारतः जापानदेशस्य हाउस ऑफ रिप्रेजेंटेटिव्स इत्यस्य अध्यक्षः नुकागा फुकुशिरो इत्येषः अपि आतङ्क्याक्रमणं भृशं निन्दितवान्। लोकसभाध्यक्षेण ओम बिरलावर्येन सह द्विपक्षीयवार्तावधौ नुकागा फुकुशिरो इत्यसौ आतङ्कवादं विरुध्य क्रियमाणे संघर्षे भारतेन सह ऐक्यभावम् अभिव्यक्तवान्। असौ उक्तवान् यत् जापानदेशः भारतेन सह अस्ति, अतः सर्वसम्भवसहायता भारतार्थं प्रदीयन्ते इति।
मुंबई महानगरे प्रवर्तमाने वेव्स सम्मेलने रिलायंस फाउंडेशन इत्यस्य संस्थापिका अथ च अध्यक्षा नीता अंबानी भारतीय संस्कृतेः विश्वस्य समक्षम् आनयनम् इति विषयके सत्रे सहभागम् अकरोत्। सत्रस्य अनन्तरं दूरदर्शनसमाचारेण सह भाषमाणा नीता अंबानी उक्तवती यत् वेव्स सम्मेलनं प्रधानमन्त्रिणः मोदिनः उत्कृष्टः प्रकल्पः अस्ति। अनेन भारतीया संस्कृतिः अथ भारतं वैश्विकपटले समायाति। ये इतना सुंदर इनिशिएटिव है प्राइम मिनिस्टर मोदी जी का, और ये इंडियन कल्चर और इंडिया को ग्लोबल स्टेज पे लाने वाला है। मैं जब से 5 साल की थी तब से भरतनाट्यम कर रही हूँ, और इसलिए मैं सब आर्टिजन्स को इतना रिस्पेक्ट देती हूँ, क्योंकि उन्होंने इतने हार्डशिप से ये आर्ट को प्रिजर्व किया हुआ है। और इसलिए हमने नीता मुकेश अंबानी कल्चरल सेंटर की शुरुआत की है 2 साल पहले। ऋतुविभागस्य अनुसारं भारतस्य उत्तरवर्तिनि पश्चिमवर्तिनि च क्षेत्रेषु अद्य धूलिझञ्झावातस्य अथ च अल्पवृष्टेः सम्भावना अस्ति। एतेन विभागेन दिल्ल्यां पीतवर्णा सञ्चेतना प्रवर्तिता अस्ति। अथापि उत्तरप्रदेशे पञ्जाबराज्ये हरियाणाराज्ये च अद्य तीव्रवायुना सह वृष्टिः सम्भाविता। ऑस्ट्रेलिया देशे निर्वाचनक्रमे मतदानं प्रवर्तमानम्। एतस्मिन् निर्वाचने एंथनी एल्बनीज़ इत्येतस्य लेबर पार्टी इत्येतत् दलं, पीटर डटन इत्येतस्य च लिबरल पार्टी इत्येतत् दलम् अन्तरा प्रमुखतया निर्वाचनपरं भवेत् रणम्। इंडियन प्रीमियर लीग इत्याख्ये प्रसिद्धे क्रिकेट क्रीडा समायोजने अद्य रॉयल चैलेंजर्स बेंगलुरु इत्येतत् दलं विरुध्य चेन्नई सुपर किंग्स इत्येतत् दलं क्रीडेत्। इयं क्रीडा अद्य सायं बेंगलुरु नगरस्य के.एम. चिन्नास्वामी प्रांगणे स्यात्। तावत् ह्यः इंडियन प्रीमियर लीग इत्याख्ये प्रसिद्धे क्रिकेट क्रीडाक्रमे गुजरात टाइटन्स इत्येतेन दलेन सनराइजर्स हैदराबाद दलं 38 धावनाङ्कैः पराभूतम्। प्रियाः वार्तावली वीक्षकाः, जानन्ति एव भवन्तः यत् प्रति सप्ताहम् इव अद्य नाम शनिवासरे वार्तावल्याः अभिनवाङ्कस्य प्रसारणं सायं 6:30 भवेत्। एतस्य एव पुनः प्रसारणं श्वः रविवासरे प्रातः 7:30 भविष्यति। क्षयत्वाच्च सर्वदा राष्ट्रीय इत्यत्र संस्कृतज्ञः तावत् ह्रस्व इकारान्वितं पदं प्रयुञ्जते। तत्र हिन्द्यां तावत् राष्ट्रीय इति एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।